कस्मिंश्चित् ग्रामे कश्चन निर्धनो ब्राह्मणः आसीत्। एकस्मिन् दिने तस्य पत्नी तम् आहूय अस्माकं ग्रामसीमायां स्थितम् अरण्यं तीर्त्वा वयम् एकं नगरम् उपगच्छामः किल। तत्र कमपि उद्योगं सम्पाद्य कुटुम्बं पालयाम। यथा तया उक्तं तथा सः ब्राह्मणः कश्चन सायङ्काले उद्योगार्थं ग्रामान्तरं गन्तुमैच्छत्। अपरस्मिन् दिने प्रातःकाले तस्य पत्नी तस्मै कांश्चित् रोटिकाः कृत्वा अदात्। ताः रोटिकाः स्वीकृत्य गृहान् निर्गतः। अपराह्णे सः वृक्षस्य अधः किञ्चित् कालं यावत् विश्रान्तिं स्वीकर्तुम् उपविष्टवान्। सः बहु बुभुक्षितः आसीत्, अतः सः भार्यया दत्ताः वस्त्रे स्थिताः रोटिकाः खादितुम् आरब्धवान्। अत्रान्तरे एका वृद्धा तत्र आगत्य ताः रोटिकाः अयाचत। दयया सः तासु रोटिकासु कांश्चन रोटिकाः तस्यै दत्तवान्। ताः रोटिकाः भुक्त्वा अपि तस्याः बुभुक्षा न उपशान्ता आसीत्। तस्मात् तस्यै अवशिष्टाः सर्वाः रोटिकाः अपि दत्तवान्। सा सन्तुष्टा भूत्वा स्वस्याः निजरूपम् अदर्शयत्। सा वनदेवता अस्ति। ब्राह्मणस्य दारिद्र्यबाधां श्रुत्वा एकां दिव्यस्थालिकां दत्त्वा उक्तवती, इयं स्थालिका त्वया कामितखाद्यानि शीघ्रं प्रसादयति इति। ब्राह्मणः तां दिव्यस्थालिकां गृहीत्वा स्वगृहं प्रति प्रस्थितवान्। क्रमशः दिक्षु अन्धकारः अजायत। मार्गमध्ये स्थिते ग्रामे तस्य ब्राह्मणस्य मित्रम् आसीत्। अतः सः तस्यां रात्रौ मित्रस्य गृहम् उपेत्य प्रातः पुनः ततः निर्गन्तुमैच्छत्। तस्य मित्रं ब्राह्मणम् आहूय आतिथ्यं दत्तवान्। उभौ रात्रौ भोजनं कृतवन्तौ। वनदेवतया अनुगृहीतां दिव्यस्थालिकां प्रति सर्वं मित्राय ब्राह्मणो वदत्। ततः विप्रः निद्रामुपगतः। ब्राह्मणः सुप्तः आसीत्। तस्य मित्रं यथा कथञ्चित् दिव्यस्थालिकां प्राप्तुमैच्छत्। सः अर्धरात्रौ उत्थाय दिव्यस्थालिकायाः स्थाने सामान्यस्थालिकाम् अस्थापयत्। अपरे द्युः ब्राह्मणः स्थालिकामादाय गृहं प्रति निवृत्तः। सः पत्न्याः कृते दिव्यस्थालिकायाः विषयम् अवदत्। सा तत् दृष्ट्वा प्रसन्ना जाता। तस्याः स्थालिकायाः महिमां दिदृक्षया तस्य पत्नी ब्राह्मणं प्रार्थितवती। सः विप्रः यथा वनदेवतया कथितं तथैव कृतवान्, किन्तु तस्य प्रयत्नः व्यर्थः अभवत्। स्थालिकातः किमपि न प्राप्तवान्। तस्य भार्या अतीव क्रुद्धा भूत्वा अब्रवीत्, सा वनदेवता त्वां वञ्चितवती, पुनः तस्याः समीपं गच्छ इति। सः ब्राह्मणो वनदेवता समीपं गत्वा, हे देवते, त्वं मां वञ्चितवती इति सकोपम् उक्तवान्। वनदेवता एवमवदत्, भोः विप्र, शान्तः भव, मां विश्वस, अहं त्वां न वञ्चितवती। ह्यः गृहं गच्छन् मार्गे त्वं कुत्रापि तिष्ठसि वा? ब्राह्मणः वनदेवतायाः वचनानि श्रुत्वा सर्वं वृत्तम् अस्मरत्। अपि च यथा वृत्तं सञ्जातं तत्सर्वं वनदेवताम् अवदत्। वनदेवता सर्वं विज्ञाय अवदत्, त्वं तव मित्रेण वञ्चितः अभवत्। सः एव तव
दिव्यस्थालिकायाः स्थाने सामान्यस्थालिकां निक्षिप्तवान्। अहमेकम् उपायं वदामि। अहं तुभ्यम् एकं दिव्यपाशम्, एकं दिव्ययष्टिं च ददामि। एतौ गृहीत्वा तस्य मित्रस्य गृहं गच्छ। सः ब्राह्मणः तौ स्वस्य स्यूते स्थापयित्वा सखस्य गृहं गतः। तस्य मित्रं ब्राह्मणं दृष्ट्वा सानन्दो भूत्वा गृहम् आहूतवान्। तौ मिलित्वा रात्रिभोजनेन कृतं। सः ब्राह्मणः मित्राय दिव्य उपकरणौ प्रति किञ्चिदपि न अकथयत्। ततः सः निद्रां गतः। यदा सः सुप्तः तदा तस्य मित्रं शनैः उत्थाय ब्राह्मणस्य स्यूते अन्वेषणम् आरब्धवान्। दिव्यरज्जुः स्यूतात् बहिः आगत्य तं बद्धः अकरोत्। समनन्तरमेव यष्टिः तस्य पृष्ठे तीव्रप्रहारान् ताडयति स्म। तान् प्रहारान् सोढुं न शक्तः सः उच्चैः आक्रन्दितवान्। प्राणरक्षणायै तं ब्राह्मणं प्रार्थितवान् च। किन्तु सः ब्राह्मणः किमपि न उक्त्वा आनन्देन द्रष्टुम् आरब्धवान्। यष्टिः मित्रं भृशम् अताडयत्। अन्ते तस्य मित्रं स्वयं कृतम् अपकारम् अकथयत्। कपटबुद्ध्या अपहृतां दिव्यस्थालिकां ब्राह्मणाय प्रत्यर्पयत्। सः ब्राह्मणः मित्रेण दत्तां दिव्यस्थालिकां गृहीत्वा गृहम् आगच्छत्। दिव्यस्थालिका तस्य जीवनं सुसम्पन्नम् अकरोत्। तदारभ्य सः ब्राह्मणः भार्यया सह सुखेन जीवति स्म। अपि च ततः परं तस्य ब्राह्मणस्य ताभ्यां पाशदण्डाभ्याम् आवश्यकता कदापि न आगता।